वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवद्भ्यः स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायकाचार्यरूपेण नियुक्तः। अद्य भवतां पुरतः व्यपदेशिवद्भावो अप्रातिपदिकेन यस्मिन् विधिस्तदादौ अल्ग्रहणे इति परिभाषाद्वयमधिकृत्य अध्यापयिष्यामि। तत्र व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषा व्यपदेशिवदेकस्मिन् इति परिभाषायाः स्वीकारात् यत्र यत्र दोषाः भवन्ति तान् दोषान् निवारयितुम् आरब्धा। यस्मिन् विधिस्तदादौ अल्ग्रहणे इति परिभाषा तु तदन्त विधेः अपवादभूता भवति। एवञ्च अस्मिन् पाठे मुख्यांशाः भवन्ति व्यपदेशिवदेकस्मिन् इति परिभाषायाः स्वीकारात् समागताः दोषाः के, व्यपदेशिवदेकस्मिन् इति परिभाषा स्वीकारात् आगतानां दोषाणां व्यपदेशिवद्भावः अप्रातिपदिकेन इति परिभाषया कथं परिहारः, किं वा अस्याः ज्ञापकम्, अस्याः प्रवृत्तिस्थलानि, यस्मिन् विधिस्तदादौ अल्ग्रहणे इति परिभाषायाः का आवश्यकता, परिभाषा प्रवृत्तौ किं बीजं, तत्र च कानि प्रमाणानि इत्येतत् सर्वम् अस्मिन् पाठे विस्तरेण निरूप्यते। इतः पूर्वं भवद्भिः व्यपदेशिवदेकस्मिन् इति इयं परिभाषा पठिता। तत्र परिभाषायां निरूपितं यत् अतय्य इत्यनेन यथा दक्ष इत्यादिभ्यः अदन्त प्रातिपदिकेभ्यः प्रत्ययविधिर्भवति तद्वत् वासुदेववाचकात् केवलात् अकारात् इयं न प्राप्नोति। केवले असहाये अकारेपि अदन्तत्व व्यवहारम् उपपाद्य इयं साधयति व्यपदेशिवदेकस्मिन् इति परिभाषा। तत्परिभाषा विषयकं ज्ञानं भवतामस्ति एव। तत्परिभाषानुरोधात् असहाये व्यपदेशिवद्भावस्वीकारात् अन्यत्र दोषाः भवन्ति। तस्मात् तदपवादभूता इयं परिभाषा पठिता व्यपदेशिवद्भावः अप्रातिपदिकेन इति। एवमेव अस्मिन् पाठे विचार्यमाणा द्वितीया परिभाषा येन विधिस्तदन्तस्य इत्यस्य अपवादभूता यस्मिन् विधिस्तदादौ अल्ग्रहणे इति। तत्र येन विधिस्तदन्तस्य इति सूत्रेण विशेषणं तदन्तस्य संज्ञा स्यात् इत्यर्थकरणात् वान्तो यी प्रत्यये इति सूत्रेपि यी इति प्रत्यये इत्यस्य विशेषणमस्ति। तस्मात् तत्र यादौ प्रत्यये इत्यर्थः न सम्भवति। तदर्थं तदन्तविधेः अपवादभूता इयं परिभाषा पठिता। अनया रीत्या अस्मिन् पाठे व्यपदेशिवदेकस्मिन् इति परिभाषा स्वीकारे दोषाणां सत्वात् प्रकृतपरिभाषया तान् दोषान् परिहर्तुं यः उपायः ग्रन्थकारेण उक्तः सः अस्याः ज्ञापकं प्रवृत्तिस्थलानि एवमेव यस्मिन् विधिस्तदादौ अल्ग्रहणे इति परिभाषायाः आवश्यकता, परिभाषा प्रवृत्तौ किं बीजं, तत्र च भाष्ये कानि प्रमाणानि इत्यादिकं सर्वं विस्तरेण विचार्यते। प्रथमं व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषायाः का आवश्यकता इति प्रतिपादयामः। अतय्य इत्यनेन यथा दक्ष इत्यादिभ्यः अदन्त प्रातिपदिकेभ्यः प्रत्ययविधिर्भवति तद्वत् वासुदेववाचकात् केवलात् अकारात् अदन्तत्वाभावात् इयं प्रत्ययः न प्राप्नोति। केवले असहाये अकारेपि अदन्तत्व व्यवहारम् उपपाद्य इयं साधनाय व्यपदेशिवत् एकस्मिन् इति परिभाषा आरब्धा। अस्याः अर्थस्तु भवद्भिः ज्ञायते एव। एकस्मिन् इत्युक्ते असहाये व्यपदेशिवत् मुख्यव्यवहारवतः इव कार्यं कर्तव्यम् इति पूर्वपरिभाषार्थः। परन्तु अस्याः परिभाषायाः अंगीकारे ये दोषाः समागच्छन्ति तेषां विवरणम् इत्थं। प्रथमं तत्र
कर्तूक्थादि सूत्रांतात् ठक् इति सूत्रेण तदधीते तद्वेद इत्यर्थे ठक् प्रत्ययो विधीयते। उक्तादिभ्य सूत्रांतेभ्यश्च। पुनः कथयामि प्रथमदोषः इत्यारभ्य। तत्र प्रथमः दोषः कर्तूक्थादि सूत्रांतात् ठक् इति सूत्रेण तदधीते तद्वेद इत्यर्थे ठक् प्रत्ययो विधीयते उक्तादिभ्य सूत्रांतेभ्यश्च। सांग्रह सूत्रिकम् इत्यादिकम् उदाहरणम्। तत्र सूत्रांतेभ्यस्तु अकल्पादेरेव ठक् प्रत्ययः कर्तव्यः इति सूत्रांतात् तु अकल्पादेरेव इष्यते इति वार्तिकेन सूच्यते। तथा च प्रकृतवार्तिकसाहाय्येन कर्तूक्थादि सूत्रांतात् ठक् इति सूत्रेण सूत्रशब्दान्तात् संग्रहसूत्र इत्यस्मात् यथा ठक् भवति तथैव व्यपदेशिवदेकस्मिन् इति परिभाषया केवलादपि सूत्रशब्दात् सूत्रान्तम् इति व्यवहारात् ठक् स्यादिति प्रथमः दोषः। एवमेव तदस्मिन्नधिकमिति दशान्ताड्डः इति सूत्रेण तदधिकम् अस्मिन् इति विग्रहे दशान्ताड् प्रत्ययः विधीयते। एकादश अधिकाः अस्मिन् इति एकादशन् इत्युदाहरणम्। अत्र दशान्त शब्दात् एकादशन् इत्यस्मात् यथा डप् प्रत्ययो भवति तथैव व्यपदेशिवदेकस्मिन् इति परिभाषया केवलादपि दशन् शब्दात् दशान्तमिति व्यवहारात् डः स्यात् इति अपरः दोषः। एवमेव एकगोपूर्वात् ठञ् नित्यम् इत्यनेन एकपूर्वात् गोपूर्वाच्च नित्यं ठञ् विधीयते मत्वर्थे। एकशतम् अस्य अस्ति इति ऐकशतिकः ऐकसहस्रिकः इत्याद्युदाहरणानि तत्र। अत्र एकपूर्वात् एकशतशब्दात् यथा ठञ् भवति तथैव व्यपदेशिवदेकस्मिन् इति परिभाषया केवलादपि एकशब्दात् एकपूर्व इति व्यवहारात् ठञ् स्यादिति अन्यः दोषः प्रसज्यते। एवञ्च व्यपदेशिवदेकस्मिन् इति परिभाषाङ्गीकारे मुख्य इव केवलेपि मुख्यव्यवहारात् उपर्युक्ताः दोषाः प्रसज्यन्ते। अतः तेषां वारणाय परिभाषा इयम् आरब्धा व्यपदेशिवद्भावो अप्रातिपदिकेन इति। अत्रापि परिभाषायां ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति पूर्वपरिभाषातः ग्रहणवता इति सम्बध्यते। तेन अस्याः परिभाषायाः अर्थः भवति यत्र सूत्रे यस्य प्रातिपदिकस्य विशिष्य तत्तद्रूपेण उच्चारणं कृतं तत्र विशिष्य उच्चारणवता प्रातिपदिकेन व्यपदेशिवद्भावो न भवति इति। अनया रीत्या यः अर्थः अस्माभिः उक्तः तस्य समन्वयं प्रकृते पश्यामः। यथा प्रकृते कर्तूक्थादिसूत्रान्तात् ठक् तदस्मिन्नधिकमिति दशान्ताड्डः एकगोपूर्वात् ठञ् नित्यम् इति सूत्रत्रयेपि अन्तादिपदघटितानि सूत्रान्त दशान्त एकगोपूर्वकानि प्रातिपदिकानि विशिष्य उच्चारितानि वर्तन्ते। एतेभ्यः प्रातिपदिकेभ्यः क्रमेण ठक् ड ठञ् प्रत्ययाः विहिताः। अतः प्रकृतपरिभाषानुसारेण विशिष्य उच्चारितवद्भ्यः प्रातिपदिकेभ्यः व्यपदेशिवद्भावं स्वीकृत्य सूत्रशब्दात् दशन् शब्दात् एकशब्दाच्च केवलात् तत्तत्सूत्रेण विहिताः प्रत्ययाः न भवन्ति। तेन व्यपदेशिवदेकस्मिन् इति परिभाषया प्रसक्ताः दोषाः अनया परिभाषया वार्यन्ते इति। अधुना अस्याः परिभाषायाः ज्ञापकं किम् इति निरूपयामः। अस्याः परिभाषायाः ज्ञापकं भवति पूर्वात् सपूर्वादिनिः इति एकयोगकर्तव्ये पृथग्योगकरणम् इति। अस्य अयमाशयः अष्टाध्याय्यां महर्षि पाणिनिना पूर्वादिनिः सपूर्वाच्च इति सूत्रद्वयं पठितम्। तत्र च क्रमेण उदाहरणानि पूर्वं कृतम् अनेन इत्यर्थे पूर्वी कटः पूर्वं कृतः अनेन इत्यर्थे कृतपूर्वी कटम् इत्यादीनि। तत्र भाष्यकारेण एवं शङ्कितं यत् पूर्वादिनिः सपूर्वाच्च इति द्वयोः सूत्रयोः स्थाने
पूर्वात् स पूर्वादिनिः इति एकयोगेन अपि केवलपूर्वशब्दे व्यपदेशिवद्भावेन स पूर्वत्वं व्यपदिश्य इनि प्रत्यये सिद्धे पूर्वी कृतपूर्वीति रूपद्वयसाधनाय कृतं पृथक्करणं व्यर्थम्। एवं पृथक्करणं व्यर्थं सत् परिभाषामिमां ज्ञापयति व्यपदेशिवद्भावो प्रातिपदिकेन इति। ज्ञापितायां तु परिभाषायां ग्रहणवता प्रातिपदिकेन व्यपदेशिवद्भावस्य निषेधात् केवल पूर्वशब्दे सपूर्वत्वम् अतिदेष्टुं न शक्यते। अतः एकयोगेन कृतपूर्वी पूर्वी इति रूपद्वयस्य असिद्धेः पृथग्योगः स्वांशे चरितार्थः। अन्यत्र फलन्तु कृतूक्तादिसूत्रान्तात् ठक् इत्यादौ केवलसूत्रशब्दे सूत्रान्तत्वस्य व्यपदेशिवद्भाव वारणेन ठगः वारणम् इत्यादि। अत्र ज्ञापकं विघटयितुं पूर्वपक्षी प्रश्नमुद्भावयति। इष्टादिभ्यश्च इति उत्तरसूत्रे अनुवृत्त्यर्थं हि पृथग्योगकरणम्। अर्थात् यत् पृथग्योगकरणं कृतं तत् परिभाषां न ज्ञापयति, यतोहि तद्व्यर्थं नास्ति इति पूर्वपक्षिणः आशयः। तदित्थं कथयति इष्टादिभ्यश्च इति उत्तरसूत्रे अनुवृत्त्यर्थं हि पृथग्योगकरणं तेन अनिष्टीत्यादि रूपाणि सिद्ध्यन्ति। तथा च पृथग्योगः यदा अनुवृत्त्यर्थं चरितार्थः तर्हि कथं वा परिभाषां ज्ञापयति इति। तत्र प्रश्नकर्तुः अयम् अभिप्रायः पृथग्योगकरणं व्यर्थं नास्ति। यतः सपूर्वाच्च इति सूत्रस्य अनुवृत्तिः इष्टादिभ्यश्च इति सूत्रे अनिष्टि इत्यादि रूपसिद्धये अपेक्षिता। इष्टादिभ्यश्च इति सूत्रे सपूर्वात् इति अनुवृत्त्या इष्टमनेन इष्टी इतिवत् सपूर्वात् अनिष्टी इति सिद्ध्यति। कृते तु एकयोगे एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति न्यायेन सपूर्वादिति एकयोगस्य अनुवृत्तिः कर्तुं न शक्यते। तस्मात् पृथग्योगकरणं कथं व्यर्थं चरितार्थमेव। अतः चरितार्थं पृथग्योगकरणं कथं वा परिभाषायाः ज्ञापकं भवितुम् अर्हति इति चेत् अत्र सिद्धान्तिनः उत्तरं पृथग्योगकरणमेव परिभाषायाः ज्ञापकं। यतः अयं योगविभागः इष्टादिभ्यश्च इति उत्तरसूत्रे अनुवृत्त्यर्थं नास्ति। एवं तर्हि अनिष्ट इत्यादि रूपाणि कथं सिद्धेयुः। एकयोगे सति एकयोगनिर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिरिति न्यायानुरोधात् उत्तरसूत्रे पूर्वात् सपूर्वादिनिः इति सूत्रात् सपूर्वादिति एकदेश कथं वा अनुवर्तेत इति शंका चेत् अत्र उच्यते पृथग्योगकरणस्य व्यर्थत्वमाशंक्य तज्ज्ञापक परभाष्येण अनिष्टि इत्यादि रूपाणाम् अनभिधानमेव इत्येव मन्तव्यम्। एकयोगेपि क्वचित् एकदेशोऽप्यनुवर्तते इति न्यायानुरोधेन उत्तरसूत्रानुवृत्तौ न किञ्चित् बाधकम्। स्पष्टमिदं येन विधिस्तदन्तस्य इति सूत्रे भाष्ये। तत्र भाष्ये किमुक्तम् इति क्रमेण प्रतिपादयामि। येन विधिस्तदन्तस्य इति सूत्रभाष्ये भाष्यकारेण आचार्य प्रवृत्तिर्ज्ञापयति भवत्येषा परिभाषा व्यपदेशिवद्भावो अप्रातिपदिकेन इति यदयं पूर्वादिनिः सपूर्वाच्च इत्याह। पूर्वादित्यंशो ज्ञापकः इत्यर्थः इति तदुपरि उद्योतकारः। ततः नैतदस्ति ज्ञापकम् अस्ति हि अन्यदेतस्य वचने प्रयोजनं किं सपूर्वात् पूर्वादिनिं वक्ष्यामीति पूर्वादित्यंशस्य ज्ञापकत्वं निराकृतं भाष्ये। पूर्वग्रहणे त्यक्ते सपूर्वादिनिः इति उच्यमाने सर्वस्मात् सपूर्वात् प्राप्नोति इति कथं ज्ञापकम् इत्यर्थः प्रदीपे वर्णितः। ततः भाष्ये यत्तर्हि योग विभागं करोति इतरता हि पूर्वात् सपूर्वादिनिः इत्येव ब्रूयात् इति पृथग् योगकरणस्य ज्ञापकत्वम् उक्तम्। एतत् भाष्य प्रामाण्यात् स्पष्टं यद् अनिष्टि इत्यादि रूपाणाम् अनभिधानमेव। पृथक्तया इष्टि इति साधयित्वा नै समासेन अनिष्टि इति यदि साध्यते तर्हि अस्माकं विप्रतिपत्तिः नास्ति। एवञ्च
एतत् प्रयोगसाधनाय कृतस्य योगविभागस्य प्रकृतपरिभाषा ज्ञापकत्वकथनम् असङ्गतं स्यात्, तस्मात् इयं परिभाषा अवश्यम् अङ्गीकर्तव्या इति आयातम्। अधुना अस्याः परिभाषायाः सत्त्वे किं प्रमाणम् इति कथ्यते। परिभाषाङ्गीकारादेव ग्रहणवता प्रातिपदिकेन व्यपदेशिवद्भावः निषिध्यते। तस्मादेव नान्तादसंख्यादेर्मट् इति सूत्रं चरितार्थं भवति। एतत् परिभाषाभावे तु पंचमः इत्यादावपि व्यपदेशिवद्भावे स्वीकृते संख्यादित्वात् असंख्यादेः इति निषेधात् मठः अप्रवृत्तौ तत्सूत्रवैयर्थ्यं स्पष्टमेव। अस्य अयं भावः नान्तादसंख्यादेर्मट् इति सूत्रेण असंख्यादेः नान्तात् परस्य डट् प्रत्ययस्य मडागमो विधीयते। यदा इयं परिभाषा नास्ति तदा ग्रहणवता प्रातिपदिकेन व्यपदेशिवद्भाव प्रवृत्तो पंचन् शब्दस्यापि संख्यादित्वात् असंख्यादेरिति निषेधेन पंचन् शब्दात् पंचानां पूर्णः इत्यर्थे तस्य पूर्णे डट् इति सूत्रेण डट् प्रत्यये कृते नान्तादसंख्यादेर्मट् इति डटः विधीयमानः मडागमः न प्राप्नोति। तथा सति कुत्रापि सूत्रस्य अप्रवृत्तौ सूत्रमेव व्यर्थं स्यात्। अतः यतः सूत्रारंभः कृतः पाणिनिना ततो ज्ञायते इयं परिभाषा वर्तते व्यपदेशिवद्भावो अप्रातिपदिकेन इति। अस्याः परिभाषायाः प्रवृत्तिस्थलानि कानि इति अधुना विचार्यते। यत् परिभाषा इयं प्रातिपदिकग्रहणे एव प्रवर्तते, न तु प्रातिपदिका प्रातिपदिकग्रहणे। तेन उगितश्च इत्यत्र न दोषः इति उगितश्च इति सूत्रभाष्ये स्पष्टम्। अस्य अयमाशयः यत् उगित् इत्युक्ते उगित् प्रातिपदिकम् उगित् प्रत्ययश्च सम्भवति। उगितश्च इति सूत्रे उभयं गृह्यते। उगित् प्रातिपदिकस्य उदाहरणं भाधातोः उणादि डवतु प्रत्ययेन निष्पन्नं भवतु इति अव्युत्पन्नं प्रातिपदिकम्। उगित् प्रत्ययस्य उदाहरणं पच् धातोः शत्रुप्रत्ययेन निष्पन्नं पचत् इति प्रातिपदिकम्। परिभाषेयं तत्रैव प्रवृत्तिमर्हति यत्र सूत्रे प्रातिपदिकस्य विशिष्य ग्रहणं कृतम्। उगितश्च इत्यत्र तु प्रातिपदिक अप्रातिपदिक साधारणस्य ग्रहणम्। अतः तत्र परिभाषायाः अप्रवृत्तेः केवलादपि उगित् प्रातिपदिकात् व्यपदेशिवद्भावेन उगिदन्तम् इति मत्वा नीप्रत्ययो विधीयते। तस्यैव फलं यत् यथा अतिभवति इत्यत्र अतिभवत् इति उगिदन्तात् यथा नीप् सिद्ध्यति तथा केवलात् भवत् शब्दादपि तेन भवति इत्यस्य सिद्धिः भवति। अतएव तत्सूत्रभाष्ये अथवा पुनरस्तु उगिदन्तात् प्रातिपदिकादिति कथं भवति महति इति व्यपदेशिवद्भावेन भविष्यति ननु चोक्तं व्यपदेशिवद्भावो प्रातिपदिकेन इति नैतत् प्रातिपदिकग्रहणं प्रातिपदिका प्रातिपदिकयोः ग्रहणम् इत्युक्तम्। अनेन भाष्येण स्पष्टं यत् इयं प्रातिपदिकग्रहणे एव प्रवर्तते न तु प्रातिपदिका प्रातिपदिकग्रहणे। अधुना इयं प्रातिपदिकग्रहणे एव प्रवर्तते इति निरूप्य अस्याः प्रत्ययविधिविषयत्वम् अस्ति इति निरूप्यते। इयं परिभाषा प्रातिपदिकग्रहणे एव प्रवर्तते, प्रातिपदिका प्रातिपदिकग्रहणे तु न इति निरूप्य अधुना परिभाषायाः प्रत्ययविधिविषयत्वं निरूप्यते। एवञ्च प्रकृतपरिभाषा ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषा च प्रत्ययविधिविषयैव, नाम यत्र प्रत्ययस्य विधि तद्विषयैव इत्यर्थः, न तु प्रत्ययविधि भिन्न ऋत्वादिविधौ अपि तद्विषया अपि इत्यर्थः। यतः ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषायाः येन विधिस्तदन्तस्य इति सूत्रस्थस्य समासप्रत्ययविधौ प्रतिषेध इति वार्तिकस्य प्रत्ययांशस्य अनुवादकत्वात् तस्याः प्रत्ययविधिविषयत्वमेव
प्रत्ययविधौ ग्रहणवता प्रातिपदिकेन तदन्तविधिप्रतिषेधः इत्यर्थः। तद्वत् प्रकृतपरिभाषायाः अपि प्रत्ययविधिविषयत्वं प्रत्ययविधौ ग्रहणवता प्रातिपदिकेन न व्यपदेशीवद्भावः इत्यर्थः इति भाष्यसम्मतम्। एतच्च असमासे निष्कादिभ्यः इति सूत्रे भाष्यकय्यटयोः स्पष्टम्। तत्र असमासे निष्कादिभ्यः इति सूत्रभाष्ये निष्कादिषु असमासग्रहणं क्रियते ज्ञापकार्थं किं ज्ञाप्यम् एतद् ज्ञापयति आचार्यः पूर्वत्र तदन्तविधेः प्रतिषेधो भवति इत्युक्त्वा प्रयोजनविचारे इदं तर्हि प्रयोजनम् आर्हादगोपुच्छसंख्यापरिमाणाट्ठक् परमगोपुच्छेन क्रीतं पारमगोपुच्छिकम् इत्युक्त्वा तदुत्तरम् एतदपि नास्ति प्रयोजनं विधौ प्रतिषेधः प्रतिषेधश्चायम् इत्युक्तं। तत्र प्रदीपे कय्यटेन विधौ प्रतिषेधः इति प्रतीकमादाय पूर्वादिनिः सपूर्वाच्च इति प्रत्ययविधौ ग्रहणवता इत्येतस्याः परिभाषायाः ज्ञापितत्वात् यत्रैव प्रत्ययो विधीयते तत्रैव अनया तदन्तविधिः प्रतिषिध्यते। अगोपुच्छसंख्यापरिमाणाद् इत्यनेन तु ठक् प्रतिषिध्यते इति न तदन्तविधिप्रतिषेधः नापि व्यपदेशिवद्भावप्रतिषेधः इत्युक्तम्। अगोपुच्छसंख्यापरिमाणाद् इत्यनेन तु ठक् प्रतिषिध्यते इति न तदन्तविधिप्रतिषेधः नापि व्यपदेशिवद्भावप्रतिषेधः इत्यादि भाष्येण स्पष्टं यत् अनयोः परिभाषयोः प्रत्ययविधिविषये एव प्रवृत्तिरिति। इयं परिभाषा प्रत्ययविधिविषया एव इत्येतस्य अधुना फलमुच्यते। अस्याः प्रत्ययविधौ प्रवृत्तिस्वीकरणस्य इदं फलं भवति यत् अहन् इति सूत्रेण अहन् इत्यस्य अन्त्यस्य ऋत्वं विधीयते पदान्ते। तत्र प्रातिपदिकं विशेषीकृत्य तदन्तविधौ अहन् शब्दान्ते परमाहन् शब्दे ऋत्वविधिः प्रवर्तते। अयञ्च ऋत्वविधिः न तु प्रत्ययविधिः। तस्मात् प्रत्ययविधिभिन्नत्वात् व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषायाः अप्रवृत्तौ व्यपदेशिवद्भावस्य अनिषेधे केवल अहन् शब्देपि तदन्तत्वं स्वीकृत्य ऋत्वं भवत्येव इत्यनया रीत्या व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषायाः विषयः समाप्तः। अधुना अस्मिन् पाठे द्वितीया परिभाषा भवति यस्मिन् विधिस्तदादावल्ग्रहणे इति। तस्याः परिभाषायाः का आवश्यकता इति उच्यते। येन विधिस्तदन्तस्य इति सूत्रेण विशेषणं तदन्तस्य संज्ञां करोति। तस्मात् वान्तोयी प्रत्यये इति सूत्रे यी इति प्रत्यये इत्यस्य विशेषणमस्ति। तस्मादत्रापि यान्ते प्रत्यये परे इत्येव अर्थः स्यात् न तु यादौ प्रत्यये परे इति अपेक्षितार्थः। तस्माद् अपेक्षितार्थः न संभवति इत्युक्ते अत्र अयं पूर्वपक्षः। शास्त्रे यान्त प्रत्यय एव अप्रसिद्धः। अतः तादृशार्थस्य असंभवात् यादौ प्रत्यये परे इत्यर्थकरणे न कापि बाधा। कथमुच्यते यादौ प्रत्यये परे इति अपेक्षितार्थः न संभवति इति चेत् अत्र सिद्धान्तः गोमयम् अत्ति इति गोमयात् तमाचष्टे इत्यर्थे णिच् प्रत्यये गोमय इ ति इति स्थितौ इष्टवद्भावेन टिलोपे गोमयु इ ति अस्यामवस्थायां गोशब्दात् यान्त प्रत्ययस्य संभवः वर्तते। अतः यान्त प्रत्ययस्य संभवात् वान्तोयी प्रत्यये इत्यत्र यादौ प्रत्यये परे इत्यपेक्षितार्थः न संभवति। अतः तदर्थ संपादिका तदन्तविधेः अपवादभूता परिभाषा भाष्ये पठिता यस्मिन् विधिस्तदादावल्ग्रहणे इति। यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषायाः अर्थः कः इत्युक्ते अस्यां परिभाषायां यस्मिन् इति सप्तम्यन्तानुकरणं तस्य च अल्ग्रहणे इत्यनेन विशेषणतया संबंधः। अल् गृह्यते येन तद् अल्ग्रहणं करणे ल्युट् स च बोधकपरः अल् बोधके इत्यर्थः। विधीयते असौ इति विधिरिति कर्मव्युत्पत्त्या कार्यमुच्यते। इत्थञ्च
अल्बोधके सप्तम्यन्ते विशेषणीभूते सति तन्निमित्तको यो विधिरुच्यते स तदादौ परतः बोध्यः इति परिभाषार्थः सम्पद्यते। एवञ्च यः परिभाषार्थः सम्पन्नः तस्य समन्वयं वान्तोयि प्रत्यय इत्यत्र पश्यामः। वान्तोयि प्रत्यय इत्यत्र यि इति य इत्यस्य सप्तमी एकवचनं, तच्च प्रत्यय इत्यस्य विशेषणीभूतम्। य इति अल् मात्रम्। एवञ्च परिभाषानुसारेण अल्बोधके यि इति सप्तम्यन्ते विशेषणीभूते सति तन्निमित्तको यकार प्रत्यय निमित्तको यो विधिः वान्तादेश विधिः स तदादौ यकारादौ प्रत्यये परतः बोध्यः। तेन गव्यम् इत्यादौ गो यत् इति स्थितौ ओकारस्य यादौ प्रत्यये परे अवादेशः सिद्ध्यति। अधुना परिभाषायाः तदन्तविधेः अपवादत्वं तत्प्रवृत्तिस्थलत्वं च एतत् उभयं निरूप्यते। इयं परिभाषा तदन्तविधेः अपवादः। तदन्तविधिस्तु विशेष्य सन्निधाने एव भवति। यत्र विशेष्यं सन्निहितं तत्रैव विशेषणस्य संभवात् विशेषणीभूतेन तदन्तविधिः क्रियते। तेन उत्सर्गसमानदेशाः अपवादाः इति न्यायेन तदन्तविधेः अपवादभूतेयं तत्रैव प्रवृत्तिम् अर्हति यत्र विशेष्यं सन्निहितम्। अतएव इको यणचि इत्यादौ अचि इति सप्तम्यन्तस्य श्रुतत्वेपि विशेष्यपदसन्निधानाभावात् तदन्तविधेः प्रसक्तिर्नास्ति इत्यतः तत्समानदेशीयस्य तदादिविधेरपि तत्र न प्रसक्तिः। इयं परिभाषा वाचनिकी भवति। येन विधिस्तदन्तस्य इति सूत्रभाष्ये वचनरूपे पठिता। तत्र हि भाष्ये यस्मिन् विधिस्तदादावल्ग्रहणे यस्मिन् विधिस्तदादाविति वक्तव्यं किं प्रयोजनम् अजिष्णुधातु भ्रुवां योर्यङ्गुवङ्गौ इति इहैव स्यात् श्रियौ भ्रुवा श्रियः भ्रुवः इत्यत्र न स्यात् इत्युक्तम्। अस्य भाष्यस्य अयमाशयः यदीयं परिभाषा न स्वीक्रियते तर्हि अचिष्णुधातु भ्रुवां योर्यङ्गुवङ्गौ इत्यत्र अंगस्य इत्यधिकारात् अंगाक्षिप्त प्रत्यये इत्यस्य विशेषणीभूते अचि नाम अज्मात्रे प्रत्यये परे इत्यर्थात् औ टा इत्यादिषु श्रियौ भ्रुवा इत्यादौ इयङ्गुवङ्गौ सिद्धेताम्। तथापि जसि शसि ङसि इत्यादि स्थलेषु अजादि प्रत्ययः न तु अज्मात्रः। तत्र अजादौ प्रत्यये इत्यर्थः करणीयश्चेत् परिभाषायाः अभावे कल्पयितुं न शक्यते। विशेषणत्वात् तत्र तदन्तविधिरेव भवेत्। तस्मात् जसि शसि ङसि इत्यादि स्थलेषु श्रियः भ्रुवः इत्यादिषु इयङ्गुवङ्गौ न प्रवर्तेताम्। अतः इयं स्वीकार्या इति अस्याः वचनं भाष्ये कृतं। तस्मात् वाचनिकी इति सिद्धम्। अधुना विचार्यते यत् परिभाषायाः प्रवृत्तौ किं निमित्तं नाम स्वरूप सति सप्तमी विशेषण विशेष्ययोः सप्तम्यन्तत्वं च अत्र परिभाषायाः प्रवृत्तौ बीजम् इति निरूप्यते। इयं परिभाषा तत्रैव प्रवर्तते यत्र स्वरूप सति सप्तमी श्रूयते। विशेषणं विशेष्यञ्च उभयमपि सप्तम्यन्तं भवतः। स्वरूप सति सप्तमी नाम या सप्तमी केवलं स्वस्याः स्वरूपस्य बोधिका। अत्र सप्तमी वर्तते इत्येतावन्मात्रस्य अर्थस्य बोधिका भवति इत्यर्थः। न तु सा स्वार्थस्य अधिकरणरूपार्थस्यापि बोधिका भवेत् इति नास्ति निर्बन्धः। एवञ्च अस्याः परिभाषायाः प्रवृत्तौ निमित्तं भवति स्वरूपसति सप्तमी। सप्तम्याः स्वरूपतः श्रवणमात्रम् अस्याः प्रवृत्तौ निमित्तं। यत्र सप्तमी श्रूयते तत्र सप्तम्यर्थः अधिकरणार्थोऽपि भवेदिति नास्ति निर्बन्धः। अतएव नेड्वशीकृति इति सूत्रे वशीकृति इति षष्ठ्यर्थे सप्तम्याः सत्वात् अधिकरणार्थस्य प्रतीत्यभावेपि प्रकृतपरिभाषायाः प्रवृत्तिस्वीकारात् तदादिविधिः भवति। ततः वशादेः कृतः इत्यर्थः सिद्ध्यति। अस्याः प्रवृत्तौ न केवलं स्वरूपसति सप्तमी एव निमित्तम् अपितु विशेषणं विशेष्यञ्च उभयमपि सप्तम्यन्तं
तत्रैव अस्याः प्रवृत्तिरित्यपि नियमः विद्यते। अयञ्च नियमः आर्धधातुकस्येड्वलादेः इत्यत्र आदिग्रहणसामर्थ्याल्लब्धः। यदि विशेषणविशेष्ययोः भिन्नविभक्तिकत्वेऽपि परिभाषायाः प्रवृत्तिः स्यात् तर्हि अस्मिन् सूत्रे वलादेः स्थाने वलि इत्युक्त्वा आर्धधातुकस्येड्वलि इति न्यासेनापि सप्तम्यन्तविशेषणे वलि इत्यस्मिन् तदादिविधिना वलादेः इत्यर्थलाभः भवितुमर्हति। तथा सति आदिग्रहणं व्यर्थं सद् ज्ञापयति यद् विशेषणविशेष्ययोः सप्तम्यन्तता एव परिभाषाप्रवृत्तौ कारणमिति। अनया रीत्या परिभाषाप्रवृत्तौ किं नियामकमिति प्रदर्श्य विशेषणविशेष्ययोः सप्तम्यन्तत्वरूपनियमस्य फलमपि प्रदर्श्यते। विशेषणविशेष्ययोः सप्तम्यन्तत्वे एव अस्याः प्रवृत्तिरिति स्वीकरणस्य फलम्। यत् डसि धुट् इत्यादौ सादेः पदस्य इत्यर्थः नैव क्रियते, यतः सूत्रेऽस्मिन् पदस्य इति षष्ठ्यन्तम् अधिकृतम् अनुवर्तते। विशेष्यवाचकञ्च तत् सि इति तस्य विशेषणम्। अत्र हि सि इति सप्तम्यन्तं चेदपि पदस्य इति विशेष्यं तु षष्ठ्यन्तं, तेन प्रकृतपरिभाषायाः तत्र न प्रवृत्तिः। अतः अत्र सूत्रे डात् परस्य सस्य धुट् इत्येव अर्थः क्रियते, न तु सादेः पदस्य धुट् इति। एवं भिन्न विभक्ति स्थलेपि परिभाषा प्रवृत्तौ षट् सन्तः इत्यादि प्रयोगेषु षड् सन्तः इति दशायां सन्त इति सादि पदस्य सत्वात् तस्य धुट् स्यात्। परन्तु षट्सु लिट्सु इत्यादिषु षड् सु इति दशायां सु इति सादि पदं नास्ति, अतो अत्र धुट् न स्यात्। अतः स्पष्टमिदं यत् परिभाषायाः प्रवृत्तौ सप्तम्यन्त पदश्रवणेऽपि विशेषणविशेष्ययोः सप्तम्यन्तत्वम् अपेक्षते, तदानीमेव इयं परिभाषा प्रवर्तते। अत्र शङ्का। प्रकृतपरिभाषा प्रवर्तये विशेषणविशेष्ययोः सप्तम्यन्तत्वम् आवश्यकम् इति नियमस्वीकारात् तीशसः लुभ ऋषरिषः सेयसिचि कृत छ्रत त्रदनृतः इत्यादौ ति इति से इति च सप्तम्यन्तविशेषणभूतानि विशेष्यञ्च अत्र आर्धधातुकस्य इति षष्ठ्यन्तं। तर्हि उभयत्र क्रमशः तादेः आर्धधातुकस्य सादेः आर्धधातुकस्य इत्यर्थः कथं वर्ण्यते, कथमयमर्थः सिद्ध्यति इत्युक्ते अत्र समाधानम् उक्तार्थलाभसिद्धिप्रकारः लघुशब्देन्दुशेखरे ग्रन्थकारेण इत्थं वर्णितः। तत्र सूत्रयोः ति से इत्यत्र प्रथमार्थे सप्तमी, सूत्रद्वयेपि यथा आर्धधातुकम् इत्यनुवर्तते तथा वलादेः इति षष्ठ्यन्तमपि। एतस्य वलादेः इत्यस्य विशेषणीभूते एकदेशे वल् पदार्थे तकार सकारयोः अभेदेन अन्वयः। तेन तकाराभिन्नो यो वल् सकाराभिन्नो यो वल् तदादेः आर्धधातुकस्य इट् इत्यनया रीत्या परिभाषायाः प्रवृत्तिं विनापि उक्तार्थलाभसम्भवः इति। इत्येतावता प्रबन्धेन यस्मिन् विधिस्तदादौ वल्ग्रहणे इति परिभाषायाः विषयोऽपि समाप्तः। अधुना अस्मिन् पाठे परिभाषाद्वयस्य ये विषयाः अस्माभिः प्रतिपादिताः तेषां संग्रहेण पुनः एकवारं कथनम् एवमस्ति। व्यपदेशिवदेकस्मिन् इति परिभाषायाः स्वीकारे कृतूक्थादिसूत्रान्ताट्ठक् तदस्मिन् अधिकमिति दशान्ताड्डः एकगो पूर्वाट्ठै नित्यम् इत्यादिभिः विधीयमानाः प्रत्ययाः केवलात् सूत्रशब्दात् केवलात् दशन शब्दात् केवलात् एकशब्दात् अपि स्युः इत्यतः तद्दोषवारणाय व्यपदेशिवद्भावो अप्रातिपदिकेन इति परिभाषा आरब्धा। अत्रापि परिभाषायां ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति पूर्वपरिभाषातः ग्रहणवता इति सम्बध्यते। तेन अस्याः परिभाषायाः अर्थो भवति यत्र सूत्रे यस्य प्रातिपदिकस्य विशिष्य नाम तत्तद्रूपेण उच्चारणं कृतं
तत्र विशिष्य उच्चारणवतः प्रातिपदिकेन व्यपदेशिवद्भावो न भवति। तथा च पूर्वोक्तेषु सूत्रेषु तत्तद्रूपेण प्रातिपदिकानां ग्रहणात् व्यपदेशिवद्भावो न भवति, तेन पूर्वोक्ताः दोषाः वार्यन्ते। पूर्वात् सपूर्वादिनि इति एकयोगे कर्तव्ये पूर्वादिनिः सपूर्वाच्च इति पृथक् योगकरणम् अस्याः ज्ञापकम्। अत एव नान्तादसंख्यादेर्मट् इति सूत्रमपि चरितार्थम्। अन्यथा एतस्याः अभावे पंचमशब्दस्यैव व्यपदेशिवद्भावात् संख्यादित्वात् असंख्यादेरेव मट् इत्यर्थात् प्रकृतेः मट् न प्राप्नोति। तथा सति सूत्रमेव व्यर्थं स्यात्। इयं प्रातिपदिकग्रहणे एव प्रवर्तते, न तु प्रातिपदिका प्रातिपदिकग्रहणे। एवमेव इयं प्रत्ययविधि विषयैव इत्यपि असमासे निष्कादिभ्य इति सूत्रभाष्ये स्पष्टम्। ततः वान्तोयी प्रत्यये इति सूत्रे तदन्तविधेः स्वीकारात् यादौ प्रत्यये परे इत्यर्थः न सिद्ध्येत्। अतः तदपवादभूता परिभाषा आरब्धा यस्मिन् विधिस्तदादा वल्ग्रहणे इति। इयं हि तदन्तविधेः अपवादः भाष्ये वचनरूपेण पठिता इति तस्माद् वाचनिकीयम् इति कथ्यते, न तु तत्र ज्ञापकं किमपि उपन्यस्तम्। अस्याः प्रवृत्तिः तत्रैव भवति यत्र स्वरूपसति सप्तमी श्रूयते, विशेषणं विशेष्यञ्च उभयमपि सप्तम्यन्तं भवतः। अयमर्थः आर्धधातुकस्येड्वलादेः इति सूत्रे आदिग्रहणसामर्थ्याल्लब्धः। तेन डहसि दुट् इत्यादौ सस्य धुट् स्यात् इत्यर्थः सार्थकः, न तु सादेः पदस्य इति। सादेः पदस्य इति स्वीकारे तु षट् सु इत्यादौ धुट् न सिद्ध्यति इत्येतत् सर्वं विस्तरेण पाठे अस्मिन् विचारितमस्माभिः। अनया रीत्या अयं पाठः समाप्तः। शुभमस्तु।